नमस्कारः। अस्मिन् ऊर्जा साक्षरता प्रशिक्षणाय पुनः स्वागतम्। ऊर्जा साक्षरतां प्राप्तुम् अस्माकं यात्रां प्रारभामहे अस्मिन् प्रथमाङ्कस्य मॉड्यूल् द्वारा। अस्मिन् मॉड्यूल् मध्ये वयं ज्ञास्यामहे यत् वयं बहु ऊर्जाम् उपयुञ्ज्महे इति। ननु भवन्तः इदानीं कियत् ऊर्जां प्रयुञ्जन्ते इति भावः न श्रोष्यन्ति। प्रस्तुतीकरणस्य अन्ते भवन्तः तद्विषये किञ्चित् विचारं प्राप्नुवन्ति। साधु तथापि वयं बहु ऊर्जायाः उपयोगं कुर्मः इति कल्पयामः। भवन्तः बहु ऊर्जायाः उपयोगं कुर्वन्ति इति कल्पयामः। अनया कल्पनया सह भवतः मनसि किम् आगच्छति? विरामं स्वीकुरुत भवन्तः बहु ऊर्जां प्रयुञ्जन्ते इति अनुभवन्तु। भवतः मनसि किम् आगच्छति? भवन्तः तद्विषये सन्तोषम् अनुभवन्ति वा दुःखम् अनुभवन्ति वा? यः कोऽपि भावः भवतः अन्तः अस्ति भवतु नाम केवलं किमपि अनुभूय भवन्तः जानन्ति यत् भवन्तः बहु ऊर्जां प्रयुञ्जन्ते इति। अतः एतत् विचारम् एताम् अवधारणां स्थापयामः यत् वयं बहु ऊर्जाम् उपयुञ्ज्महे इति। अहं कर्तुम् इच्छामि यत् अहं भवद्भ्यः चित्राणां शृङ्खलां दर्शयिष्यामि। भवद्भिः किं कर्तव्यम् इत्युक्ते एतानि चित्राणि सम्यक् अवलोक्य एतेषु चित्रेषु किं सामान्यम् इति चिन्तयितव्यम्। एतत् पश्यन्तु, एतेषु बिम्बेषु किं सामान्यम् इति चिन्तयन्तु। सम्यक् सिद्धाः वा? प्रारभामहे। एकस्य टाइल् इत्यस्य प्रतिबिम्बम् अस्तु वा? एकः मार्गः, पीठोपकरणं। भवता किं कर्तव्यम् आसीत् इति स्मर्यताम्। एतेषां सर्वेषां बिम्बानां सामान्यतां चिन्तयन्तु। अतः पीठोपकरणानि, पुष्पाणि, दन्तधावनं, दीपदण्डः, एकं बास्केट् बाल्, कार्यानं, गर्जरः, एकः सङ्केतस्तम्भः, लेखनी, अजशिशुः, छात्रः, क्रीडनकानि। अतः एतानि सर्वाणि भिन्नानि चित्राणि सन्ति ये मया भवद्भ्यः दर्शितानि। यत् पुष्पाणि, बॉक्स टेबल, सङ्केतस्तम्भः, सर्वविधवस्तूनि यत् भवन्तः दृष्टवन्तः। कल्पयतु एतेषु बिम्बेषु किं सामान्यम् इति अवगच्छतु। किं भवन्तः मां वक्तुं शक्नुवन्ति? चिन्तयन्तु एतेषु बिम्बेषु किं सामान्यम्? भवत्सु बहवः सम्यक् अनुमानं कृतवन्तः स्यात् यत् एतानि सर्वाणि वस्तूनि यत् मया भवद्भ्यः दर्शितानि तानि ऊर्जायाः उपयोगं कुर्वन्ति अथवा तेषां धावनार्थम् ऊर्जायाः आवश्यकता अस्ति इति। अथवा एतेषां सर्वेषाम् उत्पादनस्य स्वस्य निर्माणात् पूर्वम् ऊर्जायाः उपयोगः कृतः किल? अतः मया भवद्भ्यः दर्शितानां सर्वेषाम् एकं सामान्यसूत्रम् ऊर्जायाः उपयोगः अस्ति। कथं वयं किञ्चित् अधिकं विस्तरेण अवलोकयितुं शक्नुमः? न केवलम् एतानि वस्तूनि यानि मया दर्शितानि तानि ऊर्जायाः उपयोगं कुर्वन्ति, अपि तु अस्माकं दैनन्दिनजीवने बहवः वस्तूनि सन्ति। अनेकानि वस्तूनि। तदर्थम् ऊर्जा आवश्यकी यस्य विषयं वयं न अवगताः स्मः। परन्तु अहं भवन्तं जागरूकं करिष्यामि। कथं? पश्यामः। एकस्य क्रियाकलापस्य उदाहरणं गृह्णीमः यत् ऊर्जायाः उपयोगं करोति। अत्राहं भवन्तं दन्तधावनस्य उदाहरणं दर्शयिष्यामि यत् अतीव सरलम् उदाहरणम् अस्ति। आशासे ये मम वचनं शृण्वन्ति ते सर्वे प्रातःकाले दन्तधावनं कृतवन्तः इति। यदि न तर्हि भवतः प्रतिवेशिनः ज्ञास्यन्ति। परन्तु तथापि दन्तधावनस्य कियत् ऊर्जायाः आवश्यकता भवति इति उदाहरणं गृह्णीमः। भवद्भ्यः वयं कियत् ऊर्जाम् उपयुञ्ज्महे इत्यस्य ज्ञानम् अस्ति वा? प्रायः न। तथापि पश्यामः। दन्तधावनार्थं भवतः किम् आवश्यकम्? प्रथमं भवतः आवश्यकं वस्तु दन्तपिष्टं न वा? यदि भवतः दन्तपिष्टस्य आवश्यकता अस्ति तर्हि प्रथमं दन्तपिष्टस्य उत्पत्तेः आवश्यकता वर्तते। तदर्थं यन्त्राणि भवितुमर्हन्ति। यन्त्रेण शक्तिः गृहीतव्या भविष्यति।
दन्तपिष्टस्य निर्माणात् पूर्वं किमपि भवितव्यं भविष्यति किल, अपि तु भवद्भिः तस्य पैकेज अपि करणीयम्। यत् आवश्यकं तत् पैकेजिंग कर्तुं तत् पेटिकां निर्मातुं कार्डबोर्ड इत्यस्य आवश्यकता भवति, तथा च कार्डबोर्ड इत्यस्य उपरि किमपि मुद्रयितुम् ऊर्जायाः अपि आवश्यकता भवति। अतः पैकेजिंग इत्यत्र अपि ऊर्जायाः आवश्यकता भवति। अथ किमन्यत् तस्य परिवहनं कर्तव्यम् अस्ति। यत् दन्तपिष्टं भवन्तः उपयुञ्जन्ते, भवन्तः कदापि न जानन्ति यत् तत् 100 किलोमीटर दूरे, 200, 500 वा 1000 वा किलोमीटर दूरे कुत्र निर्मितम् अस्ति, परन्तु तस्य परिवहनं कर्तव्यम् अस्ति। तदर्थमपि ऊर्जायाः आवश्यकता वर्तते किल, किमन्यत् दन्तपिष्टस्य सङ्ग्रहणस्य अपि आवश्यकता वर्तते। यत्र भवन्तः गत्वा दन्तधावनं क्रीणन्ति तत्र आपणे वा माल् मध्ये वा तत् सङ्ग्रहीतव्यम्। दन्तपिष्टस्य सङ्ग्रहणार्थम् अपि ऊर्जायाः आवश्यकता भवति। दीपाः, एसी, सर्वविधवस्तूनि, तदर्थम् ऊर्जा आवश्यकी। भवन्तः दन्तपिष्टं क्रीणन्ति, तत्रापि ऊर्जा आवश्यकी इत्यस्ति दन्तधावनस्य यात्रा। कल्पयन्तु दन्तधावनस्य उत्पादनम् आरभ्य पैकेजिंग, परिवहनं, सङ्ग्रहणं यावत् सर्वेभ्यः ऊर्जायाः आवश्यकता भवति। परन्तु भवन्तः न केवलं दन्तधावनार्थं दन्तपिष्टस्य उपयोगं कुर्वन्ति, अन्येषां बहूनां वस्तूनाम् आवश्यकताम् अनुभवन्ति, सत्यं वा? दन्तधावनार्थम् अन्ये कानि वस्तूनि आवश्यकानि सन्ति? साधु भवतः दन्तकूर्चस्य आवश्यकता अस्ति। दन्तकूर्चस्य कृते च भवता समानयात्रा करणीया। यात्राः के सन्ति? उत्पादयन्तु, सम्पुटं कुर्वन्तु, तस्य परिवहनं कृत्वा सङ्ग्रहणं कुर्वन्तु। जलोत्क्षेपणाय अपि भवन्तः उत्तोलनयन्त्रस्य आवश्यकताम् अनुभवन्ति। पुनः समानं निर्माणं, पैकेजिंग, परिवहनं, सङ्ग्रहणं च सर्वेभ्यः ऊर्जायाः आवश्यकता भवति। प्रक्षालनकुण्डस्य आवश्यकता अस्ति। तत् प्रक्षालनकुण्डं सिरेमिक् निर्मित सामग्री अस्ति। प्रक्षालनकुण्डं निर्मातुम् अतीव उच्चतापमानस्य आवश्यकता भवति। तस्य सङ्ग्रहणं, परिवहनं च पुनः बहु ऊर्जा आवश्यकी भवति। किमन्यत् उदाशयः अपि आवश्यकः। तदर्थम् ऊर्जा आवश्यकी। जलोत्तालनार्थं नलिका अपि आवश्यकी अस्ति। तथा नलिका च अयः लोहो वा भवति। निर्माणार्थं, द्रवणार्थम्, आकारं दातुं, परिवहनार्थं, सङ्कुलीकरणार्थं च ऊर्जा आवश्यकी भवति। प्रातःकाले मुखं द्रष्टुं दर्पणस्य अपि आवश्यकता भवति। दर्पणः पुनः क्वार्ट्स् सामग्री अस्ति यस्य निर्माणार्थम् ऊर्जायाः आवश्यकता भवति। भवतः मुखं द्रष्टुं विद्युद्दीपस्य आवश्यकता भवति। स्नानगृहे प्रकाशः आवश्यकः, अतः विद्युद्दीपः आवश्यकः। कल्पयतु यत् भवतः दन्तधावनार्थम् एतावन्ति वस्तूनि आवश्यकानि सन्ति, तथा च ऊर्जा अपि। न केवलम् एतेषां वस्तूनां निर्माणं, पैकेजिंग, परिवहनं, सङ्ग्रहणं च, अपि तु विद्युद्दीपस्य प्रज्वालनाय विद्युदपि आवश्यकम्। जलम् उपरि उत्तोलनार्थम् अपि विद्युत् आवश्यकम्। तदपि ऊर्जा एव। कियत् ऊर्जा आवश्यकी इति कल्पयतु। अहो देवा! एकस्मिन्नेव दन्तधावनस्य लघुकार्ये एतावता ऊर्जायाः आवश्यकता भवति। केवलम् एकं सरलं कार्यं किल, कतिपयनिमेषाणां क्रियाकलापः। एतस्य आधारेण भवन्तः पूर्णं दिनं प्रतिदिनं कल्पयितुं शक्नुवन्ति यत् भवन्तः दैनन्दिनजीवने येषु स्थानेषु यानि वस्तूनि उपयुञ्जन्ते तेषु कियत् ऊर्जायाः आवश्यकता भवति इति। वस्तुतः बहु भविष्यति किल। आशासे भवद्भिः तस्य भावः प्राप्तः। साधु, अधुना पुनः पृच्छामि। वयं बहु ऊर्जाम् उपयुञ्ज्महे इति ज्ञात्वा, भवन्तः बहु ऊर्जाम् उपयुञ्जन्ते इति ज्ञात्वा भवतः मनसि किम् आगच्छन्ति? भवतः मनसि उत्तमः भावः अस्ति वा, दुःखम् अस्ति वा? तथापि अहं केवलं भवद्भ्यः एतत् प्रश्नं स्थापयितुम् इच्छामि, येन न्यूनातिन्यूनं भवन्तः तस्य विषये चिन्तनम् आरभन्ते। एतत् व्याख्यानं स्पोकन् ट्युटोरियल् टीम् IIT बॉम्बे इत्यनेन अनुवादितं, डब् च कृतम् अस्ति।